दशकं 58 मालिनी छन्दस् त्वयि विहरणलोले बालजालैः प्रलम्ब प्रमथनसविलम्बे धेनवः स्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषीकाख्यमीषां बभूवुः अनधिगतनिदाघक्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भस्याकुलास्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्यसञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवतिः सर्वतोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्गा अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्व नु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि बभृतिरेते हन्त भाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाटलदिप्रसवनिकरमात्रग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजनवहन्तः पङ्खमुच्चोषयन्तम् तव भुजवदुधञ्चत् भूरि तेजः प्रभावं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुस्तुल्यभाभिः विकसधमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवखेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्ब स्तोमपुष्पाञ्जलिञ्च प्रविदधनुबेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्।